ওম নম ভগবতে রামকৃষ্ণায় আজকের মনন এই পর্বে শ্রী গ্রন্থ থেকে নবম অধ্যায়ে বধ এটি পাঠ করা হচ্ছে অথ নবম অধ্যায় বধ রাজোবাচ

चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भंश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्बहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटा क्रुद्धा हन्तुं देवीम् उपायय आजगाम महावीर्य शुम्भोऽपि शबलैर्वृताः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धामतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षामतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्ताञ्छंस्ताभ्यां चण्डिका श्वशरोत्करैः तारयामास चङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितां खड्गं चर्मचादाय सुप्रभम् अतारयन्मूर्ध्नि सिंहं दिव्या वाहनमूत्तमं तारिते वाहने देवि खुरप्रेणासिमूत्तमं निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तमप्यश्व द्विधाचक्रे चक्रणाभिमुखागतम् कोपादा निशुंभोतो शूल जग्राह दान आयांतम मुष्टिपातेन दिवी तच्चाप्यचूर्णय अभी दथ गदा चिक्षेप चंडिकां प्रति सा दिव्या त्रिशूलन भिन्ना भस्ता तता परशुहस्त तमत दैतपुंगव आहत्य देवी अपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्ध प्रजाजौ अन्तुमम्बिकां सारथस्तथात्युच्चैक्रीतपरमायुधैर्भुजैरष्टाभिरतुलैर्व्याप्याशेषम्बभो नभः तमायांतम समालोक्य देवी शंखाम अवादयत जा शब्दं चा विधुनशश्च कालातीव दुस्सहम निज घंटाश्रनेन च समस्त दैत्य सैन्यानां तथा सिंहो महानादैत्यजीते भ महामदै पूरयामास गगनं गां तथोपदिशोदश तत्काली समुत्पत्य गगनं क्ष्वामतारयत् कराभ्यां तन्निनादेन प्राक्ष्णास्तेतिरोहिताः अट्टाट्टहासमशिवं शिवधूती चकारः तैशब्दैर्सुरास्त्रेषु शुम्भकोपं परमजयौ दियात्मं तिष्ठतिष्ठेति व्यजहाराम्बिका यदा तदा जयत तदाज्तराकाश संस्थित शुंभिगत मुक्ताज्वालाषण आया भाषा निरस्ता महोल्कया सिंहनादेन शुंभस्प्तमोक्रयांतर घोरो जितना नवनीपते शुम्भमुक्ताञ्छन् देवी शुम्भस्तत्प्रहिताञ्छन् चिच्छेदाश्रैरुग्रैशतशोथ सहस्रशा तत सा चण्डिका क्रुद्धा शूलनाभिजघान तं स तदाभिहतो भूमौ मूर्च्छितो निपपातः ततो निशुम्भ सम्प्राप्य चेतनामात्कार्मुकः आजघान शरैर्देवीं कालिं केसरिणं तथा पुनश्च कृत्वा बाहूनाम् अयूतं धनुजेश्वरः चक्रायुधेनदितिजश्छादयामास चण्डिकम् ततो भगवति क्रुद्धा दुर्गा दुर्गार्तिनाशिनि चिच्छेदतानि चक्राणि स्वसरै सयकांश्च तान् ततो निशुम्भवेगेन आदाय चण्डिकाम् अभ्यधावत वैहन्तुं दयितसेनासमावृताः तस्यापत एवाशु गदां चिच्छेदचण्डिका खड्गेनाशितधारेण स च शूलं समाददे शूलहस्तं समायन्तं अमरार्दनं हृदि विव्याधशूलेन बेगाभिद्धेन चण्डिका भिन्न शूलेना तूलन हृदय महाबलो महवीर्य तिषेती वदन तस्या निष्क्रामतो देवी प्रहस्य शणव तता शिशिच्छेदेन तत्सा वतुवि तत सिंह चखादग्रदंगाक्षुन शिरोधरान्सुरा तां तथा काली शिव तथा परन कुमारी शक्ति केचिन केचिन्नेशुर महासुरा ब्रह्माणी मंत्रपूतेन मंत्रपूते ना तोएना ने निराकृता हा माहेश्वरीत्र शूले ना भिन्ना पेतुस परे बालाहि तुंड घाते ना केचिच चुरने कृता भवे खंडन खंडन चचकडे ना वैष्णव्या दानवाकृता वज्रेण चिन्हिहस्ताग्र विमुक्न तथापरे केचिद्वेशूरसुरा केचिन्न काली शिवदूती मृगाधिपि केचिव विनेशूरसुरा कचिन्न महावात्ता काली शिवदूती मृगाधिपय इति सवर्णिके मन्वन्तरे देवीमहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः ॐ शान्ति शान्ति शान्तिः हरिः ॐ तस्य श्रीरामकृष्णार्पणमस्तु